ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ
देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतद्धारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतद्धारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतद्धारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतद्धारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतद्धारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतद्धारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। ॐ पितृगणाय विद्महे जगतद्धारिणी धीमहि तन्नो पितरोः प्रचोदयात्। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः।